अथ 25तमोऽध्यायः। कन्याराशेः हस्तनक्षत्रस्य प्रथमचरणम्। शिव उवाच स्वर्णकारो वसद्देवी पुरे भोजकटे शुभे स्त्री च तस्य महादुष्टा परपुंसीरता सदा तद्गृहे वैश्यये कोऽपि यागतो धनसंयुतः स्वर्णकारस्य वैश्यस्य दृढा प्रीतिरभूतदा व्यापारार्थं गृहीतं तु वैश्यस्वर्णं तदा प्रिये फलं शतमितं देवी विक्रयं चाकरोत् किल स्वर्णकारस्य या पत्नी सुन्दरी कुलटापरा प्रीत्या तदा भजत् पत्नी वैश्यस्य धानकाय वै एवं बहुगते काले वैश्यस्य मरणे सति पश्चान्मृतस्तदा सोऽपि स्वर्णकारो वरानने उभौ च नरके यातौ बहुकालं तु दोषतः युगमेकमितं देवी भुक्त्वा नरकयातनां नरकान्निःसृतो तौ तु श्वानयोनिं तदा गतौ पुनर्वृषभयोनिं च नरयोनिं ततो गतौ महाधनसमायुक्तो देशे पुण्यतमे शुभे पूर्वजन्मप्रसङ्गेन स वैश्यं पुत्रतां गतेः भार्या तस्य तु भो देवी या पुरा व्यभिचारिणी पुत्रोत्पत्तिस्तदा तस्यां मरणं शीघ्रमाप्तवान् शरीरे महती पीडा सततं चिन्तयायुतः अस्य शान्तिं प्रवक्ष्यामि यथोक्तं शृणु वल्लभे गृहवित्ताष्टमं भागं पुण्यकार्यं च कारयेत् जातवेदेति मन्त्रेण पञ्चायुतजपं तथा दशांशं हवनं कुर्यात् तर्पणं मार्जनं तथा पापशान्त्यै च भो देवी भोजयेत् ब्राह्मणं शतं गोदानं विशेषेण शय्यादानं तथा प्रिये प्रतिमां कारये देवी सुवर्णस्य तदा शुभे एकादशफलेनैव रचितां वस्त्रभूषितां पूजयेद्विविधै देवी मन्त्रेणानेन वै शिवे श्रीविष्णु पुण्डरीकाक्ष भुवनानां च पालकः चन्दनै प्रतिमां देवी पूजयामि गृहाण भोः श्रीं शङ्खाय नमः श्रीं चक्राय नमः श्रीं गदाय नमः श्रीं शार्ङ्गाय नमः श्रीं गरुडाय नमः श्रीं नन्दाय नमः श्रीं सुनन्दाय नमः श्रीं जयाय नमः श्रीं विजयाय नमः श्रीं किरीटिनमहादेव शङ्खचक्रगदाधर पापं मया कृतं पूर्वं तत्क्षमस्व दयानिधे ततः प्रदक्षिणां कुर्यात् पत्न्या सह वरानने प्रतिमां पूजितां चैव ब्राह्मणाय समर्पयेत् एवं कृते तदा देवी पुत्रो भवति नान्यथा रोगाः सर्वे क्षयं यान्ति नात्र कार्या विचारणा इति 25तमोऽध्यायः।